जलप्रवाहपावितस्थले गलैवलम्ब्य लम्बितां भुजङ्गतुङ्गमालिकाम् डमड्डमड्डमड्डमन्यनादवडड्डमर्वयम् चकारचण्डताण्डवं तनोतु नः शिवः शिवम्। धगद्धगद्धगज्ज्वलललाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रतिक्षणं मम धगद्धगद्धगज्ज्वलललाटपट्टपावके जटाकटाह सम्भ्रम भ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलललाटपट्टपावके किशोरचन्द्रशेखरे रतिप्रतिक्षणं मम धराधरेन्द्रनन्दिनी विलासबन्धुबन्धुर स्फुरद्दिगन्तसन्तति प्रमोदमान मानसे कृपाकटाक्षधोरणी निरुद्ध दुर्धरापदी क्वचिद्दिगम्बरे मनो विनोद मे तु वस्तुनि। जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रवप्रलिप्तदिग्वधूमुखे मदान्धसिन्धुरस्फुरत्वगुत्तरीयमेदुरे मनो विनोदमद्भुतं बिभर्तु भूतभर्तरि। सहस्रलोचन प्रभृत्य शेषलेखशेखर प्रसूनधूलिधोरणी विधूसराङ्घ्रिपीठपुः भुजङ्गराजमालया निबद्धजाटजूटकः श्रियै चिराय जायतां चकोरबन्धुशेखर। निलिम्पनिर्झरीधरस्तनोतु कृत्तिसिन्धुरः कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः प्रफुल्लनीलपङ्कज प्रपञ्चकालिमप्रभावलम्बिकण्ठकन्दलीरुचिप्रबद्धकन्दरम् स्मरच्छिदं पुरच्छिदं भरच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं तमन्तकच्छिदं भजे। अखर्ह सर्ह मङ्गला कला कदम्ब मञ्जरी रसप्रवाह माधुरी विजृम्भणा मधुरतम् जयद्धदभ्रविभ्रम भ्रमद्भुजङ्गमश्वसदि निर्गमत्क्रमस्फुरत्कराल मृदङ्गतुङ्गमङ्गलध्वनिक्रमग्रवर्तित प्रचण्डताण्डर शिवः। दृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्रजोर्गरिष्ठरत्नलोष्ठयोः सुहृद्विपक्षपक्षयोः तृणारविन्दचक्षुषो प्रजामही महेन्द्रयोः समं प्रवर्तयन्मन कदा सदा शिवं भजे। कदा निलिम्पनिर्झरी निकुञ्जकोटरे वसन् विमुक्तदुर्मतिः सदा शिरः स्थमञ्जलिं वहन् विमुक्तलोललोचनो ललामभाललग्नकः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। निलिम्पनाथनागरी कदम्बमौलमल्लिका निगुम्फनिर्भक्षरन् मधुष्णिका मनोहरः तनोतु नो मनोमुदं विनोदिनी महर्निशं परिश्रयं परं पदं तदङ्गजद्विषाचयः। प्रचण्डवाडवानलप्रभाशुभप्रचारिणी महाष्टसिद्धिकामिनी जनाहूतजल्पना भवन्तवामलोचनो विवाहकालिकध्वनि शिवेति मन्त्रमोचनो जगच्चराय। हिमित्थिमेवमुक्कमुत्कमोत्तमंस्तदुन्तखंस्परन्थुमण्डनावशुद्धिमेति सन्ततु अविवरो सुबक्किमाशयाङ्गिनाङ्गभातदुं सुशङ्करस्य चिन्वनो उगावसाद समये सबन्द्रदीतं यः शम्भुपूजनात् परं कर्तदीपनोषे तिष्ठस्थिराम्रट्पवगें अयोक्कामु लक्ष्मीं सदैव सुनुकीन्त्रडगातिशंहम्।